श्रीरामरक्षास्तोत्रम् विनियोगः। अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य बुधकौशिकऋषिः श्रीसीतारामचन्द्रो देवता अनुष्टुप् छन्दः सीताशक्तिः। श्रीमान् हनुमान् कीलकम् श्रीरामचन्द्रप्रीत्यर्थे रामरक्षास्तोत्रपाठे विनियोगः। अथ ध्यानम्। ध्यायेदाजानुबाहुम् धृतशरदनुसम्बद्धपद्मासनस्थम् पीतम् वासोपसानम् नवकमलदलस्पर्धिनेत्रम् प्रसन्नम् वामाङ्कारूढसीतामुखकमलविलल्लोचनम् नीरदाभम् नानालङ्कारदीप्तम् ददतमुरुजटामण्डलम् रामचन्द्रम्। स्तोत्रम्। चरितम् रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरम् पुंसाम् महापातकनाशनम् ध्यात्वा नीलोत्पलश्यामम् रामम् राजीवलोचनम् जानकी लक्ष्मणोपेतम् जटामुकुटमण्डितम् शासितोडधनुर्बाणापाणिन्नक्तम् चरान्तकम् स्वलीलया जगत्त्रातो माविर्भूतमजम् विभुम् रामरक्षाम् पठेत् प्राज्ञः पापग्निम् सर्वकामदाम् शिरो मे राघवः पातु हालम् दशरथात्मजः कौसल्ययो दृशो पातु विश्वामित्रप्रियः श्रुते घ्राणम् पातु मखत्राता मुखम् सौमित्रिवत्सलः जिह्वाम् विद्यानिधिः पातु कण्ठम् भरतवन्दितः स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः करौ सीतापतिः पातु हृदयम् जामदग्नचेत् मध्यम् पातु करध्वंसेनाभिम् जाम्बवदाश्रयः सुग्रीवे साकनी पातु सग्धनी हनुमत्प्रभुः ऊरो रघुत्तमः पातु रक्षाकुलविनाशकृत् जानुनी सेतुकृत् पातु जङ्गे दशमुखान्तकः पादो विभीषणश्रीदः पातु रामोऽखिलम् वपुः एताम् रामबलोपेताम् रक्षाम् यः सुकृती पठेत् साचिरायुः सुखे पुत्रे विजयी विनयी भवेत् पातालभूतलभ्योमचारिणश्चद्मचारिणः न दृष्टमपि सक्तास्ते रक्षितम् रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्भुक्तिम् भुक्तिम् च विन्दते जगच्चैत्रैकमन्त्रेण रामनाम्नाभिरक्षितम् यः कण्ठे धारयेत् तस्य करस्था सर्वसिद्धयः वज्रपञ्जरनामेदम् यो रामकवच स्मरे अव्याहताज्ञः सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने राम रक्षामिमाम् हरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः आरामः कल्पवृक्षाणाम् विरामः सकलापदाम् अभिरामस्त्रिलोकानाम् रामः श्रीमान् सनः प्रभुः तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ चिरकृष्णाजिनाम्बरौ फलमूलाशिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्येतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुस्मतां रक्षाकुलनिहन्तारौ त्रायेतां नो रघुत्तमौ आद्यसज्जधनुषा विसुस्पृशा वक्षया शुगनशङ्गसङ्गिनौ रक्षणाय मम रामलक्ष्मणा वक्रतः पतिशतैव गच्छताम् सन्नदा कवचे गङ्गे चापबाणधरो युवा गच्छन्मनोरथानश्च रामः पातु स लक्ष्मणः रामो दाशरथिः सूरो लक्ष्मणानुचरो बले काकुत्स्थः पुरुषः पूर्णः कौसल्येयो रघुत्तमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकी वल्लभः श्रीमानः प्रमेय पराक्रमः इत्येतानि च पन्नित्यम् मद्भक्तः श्रद्धयान्वितः अश्वमेधाधिकम् पुण्यम् सम्प्राप्नोति न संशयः रामम् दोर्वादलश्यामम् पद्माक्षम् पीतवाससम् स्तुवन्ति नाभिर्दिव्यैर्न ते संसारिणो नरा
रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तिमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रामरारिं रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताय पतये नमः। श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्र चरणौ मनसा स्मरामि श्रीरामचन्द्र चरणौ वचसा गृह्णामि श्रीरामचन्द्र चरणौ शिरसा नमामि श्रीरामचन्द्र चरणौ शरणं प्रपद्ये। माता रामो मत्पिता रामचन्द्र स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालुर्नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयोधमुख्यं श्रीरामदूतं शरणं प्रपद्ये। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। अर्जनं भवबीजानामर्जनं सुखसम्पदाम् अर्जनं यमदूतानां राम रामेति गर्जनं रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचरचमो रामाय तस्मै नमः। रामन्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहं रामे चित्तलयः सदा भवतु मे भो राम मामुद्वर राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। इति श्रीरामरक्षास्तोत्रं सम्पूर्णम्।